एकादशोऽध्यायः नारायणीस्तुतिः ध्यानम् ॐ बालरविद्युतिमिन्दुकिरीटान् तुङ्गकुचान्नयनत्रययुक्ताम् स्मेरमुखीम् वरदाङ्कुशपाशाभीतिकराम् प्रभजे भुवनेशीम् ॐ ऋषिरुवाच देव्याहते तत्र महासुरेन्द्रे सेन्द्रासुरा वह्नि पुरोगमास्ताम् कात्यायनीम् तुष्टुवुरिष्टाभात् विकाशिवक्त्राब्जविकासिताशाः देवि प्रपन्नार्तिहरे प्रसीद प्रसीदमातर्जगतोऽखिलस्य प्रसीदविश्वेश्वरि पाहि विश्वम् त्वमीश्वरी चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतत् आप्यायते कृत्स्नमलङ्घ्यवीर्ये त्वम् शक्तिरनन्तवीर्या विश्वस्य बीजम् परमासि मायाम् सम्मोहितम् देवि समस्तमेतत् त्वम् वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवी भुक्तिमुक्तिप्रदायिनी त्वं स्तुता स्तुत एका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनि विश्वस्योपरतो शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरिनारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोऽस्तु ते शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्बःक्षरिके देवि नारायणि नमोऽस्तु ते